हरिः नमस्तेभ्यः। इदानीं कार्यशालायाः द्वितीयं दिनं तत्र चर्चनीयः विषयः वर्तते भाषाशुद्धिः इति अंशः। गते दिने अपि भवद्भिः एतस्मिन् विषये चर्चा कृता आसीत्। संभाजी पाटिल महोदयः तैः तत्र चर्चा कृता। तस्यैव अनुवर्तनं किञ्चित् करोमि। केचन विषयाः तत्र सामान्येन अस्माभिः चिन्तनीयाः विषयाः केचन। तस्यैव प्रस्तुतिं करोमि। महाभाष्ये व्याकरणस्य प्रमाणभूतग्रन्थः वर्तते महाभाष्यं तस्मिन् महाभाष्ये व्याकरणस्य प्रयोजनानि कानि इति चेत् तत्र एकं भाष्यकारः वदति, तत्र एकः श्लोकः वर्तते, यस्तु प्रयुक्ते कुशलो विशेषे शब्दान् तथावत् व्यवहारकाले सोनन्तमाप्नोति जयं परत्र वाक्योऽपि दृश्यति चापशब्दे। तस्य तात्पर्यमिदमस्ति, यः साधुशब्दान् समीचीनान् शब्दान् व्यवहारकाले यथावत् प्रयोगं करोति सः अनन्तं जयम् आप्नोति, न केवलम् अस्मिन् लोके परस्मिन्नपि लोके। एवम् अपशब्दप्रयोगे वाग्योगवित् नाम यः वाग्मी पुरुषः दृश्यते, तस्य दोषः भवति, अपकीर्तिर्भवति। तस्य तु इदं तात्पर्यं वर्तते, अस्माकं व्यवहारः सर्वोऽपि भाषामाश्रित्य वर्तते, शब्दमाश्रित्य वर्तते। तदेव खलु लोके व्यवहारः नाम तत्र शब्दः स्यादेव। शब्दं विना व्यवहारः नैव शक्यते। यत्किञ्चित् ज्ञानम् अस्मिन् लोके वर्तते तर्हि तस्य शब्दोऽपि वर्तते। वयं जानीमः वा न वा इति अन्यः विषयः, अस्माकं ज्ञानम् अस्ति वा न वा सः अन्यः विषयः। किन्तु अस्मिन् जगति तादृशम् एकमपि वस्तु नास्ति यस्य ज्ञानमस्ति चेत् तस्य शब्दः नास्ति। अतः ज्ञानं शब्दः उभयमपि एकस्यैव नानकस्य पक्षद्वयमिव, पार्श्वद्वयं यथा अस्ति तथैव अस्ति। तर्हि व्यवहारे अस्यैव विनिमयः भवति। ज्ञानस्य विनिमयः नाम शब्दस्यैव विनिमयः। यदि तत्र सम्यक् शब्दानां विनिमयः न भवति तर्हि ज्ञानस्यापि सम्यक् विनिमयः नैव भविष्यति।
इदानीं तु अस्माकं पुरस्तात् बहूनि उदाहरणानि सन्ति। अत्यन्तं सरलं भवति यदा भवन्तः अनुवादं करिष्यन्ति। अनुवादः नाम किमस्ति? एकस्याः भाषायाः विषयस्य भाषान्तरे स्वीकरणं। यदा वयम् अनुवादं कुर्मः तदा भवन्तः यदा अनुवादं करोति तस्मिन् काले इदं तु भवद्भिः स्पष्टम् अनुभूतं स्यात्। अस्माभिः कश्चन शब्दः तत्स्थाने प्रयुक्तः भवति। इदानीं किञ्चित् वक्तव्यं, तदर्थम् अस्माभिः किञ्चित् चिन्तितं, मनसि चिन्ता कृता, ततः परं चिन्तितस्य विषयस्य यदा शब्दैः प्रकाशः क्रियते तदा बहुधा एवं सम्भवति अन्यः अर्थः अथवा यादृशे अर्थस्य अस्माकं मनसि यादृशार्थस्य स्फुरणमासीत् सैव अर्थः अन्यस्य कृते न आसीत्। विशिष्य राजनीतिक्षेत्रे इदं तु बहुधा श्रूयते। कश्चित् किमपि वदति, कोलाहलः भवति चेत् वदति सः अर्थः नासीत्, मम कथनस्य तत् तात्पर्यं नास्ति, सः अर्थः नास्ति। यद्यपि सः तदेव मनसि कृत्वा कृतवान् स्यात्, तादृशेव अर्थः मनसि कृतः स्यात् तर्हि सः वक्तुं तद्वदति अयमर्थः न विवक्षितः। कदाचित् स्वतः एव तत् सम्भवति। अस्माकं भाषणकाले वयं केषाञ्चित् शब्दानां प्रयोगं कुर्मः, किन्तु यः अर्थः अस्माकं विवक्षितः तद् न भवति, अन्यः अर्थः भवति। इदमेव तत्त्वं तत्र निहितमस्ति। यस्तु प्रेमितो कुशलो विशेषः। शब्दः ज्ञातः इत्येतावता पर्याप्तं नास्ति, तस्य प्रयोगः अपि सम्यक् करणीयः। यस्मिन् यादृशप्रयोगः कर्तव्यः तस्मिन् स्थाने तादृशः एव प्रयोगः कर्तव्यः। इतस्ततः भवति चेत् अर्थः अपि तथैव भवति। तर्हि उद्दिष्टस्य अर्थस्य प्राप्तिः परस्य कृते न भवति। अस्माकं कार्यं तु तदेव अस्ति, ज्ञानस्य संक्रमणं। शिक्षकाणां कार्यं नाम किमस्ति? यदस्माकं ज्ञानमस्ति तत् छात्रेभ्यः दीयते। तत्र यदि एवं सम्भवति, चिन्तयतु, यः शब्दः अस्माभिः प्रयुक्तः भवति सः शब्दः अभीष्टम् अर्थं न बोधयति, छात्रेण अन्यः अर्थः गृहीतः, तर्हि महती क्षतिः ज्ञानक्षेत्रे सम्भवति। अतः तस्य निवारणार्थमेव वयं किञ्चित् प्रयासं कुर्मः, येन तादृशदोषाः अस्माकं भाषासु न स्यात्। इदं तु केवलं संस्कृतविषये इति न चिन्तनीयम्। एते अंशाः तु सामान्याः अंशाः। भाषा सामान्यस्य विषये, संस्कृतविषये यदा चिन्तनं कुर्मः, बहूनां संस्कृतज्ञानामपि एवं भावना वर्तते यत् संस्कृतविषये चिन्तयति चेत् संस्कृतभाषाम् आश्रित्य चिन्तयामः, संस्कृतविषये तावदेव तस्य सीमा अस्ति। तथा नास्ति। संस्कृतभाषायाः या सीमा वर्तते, भाषा अतिरिच्यापि तत्रत्य चिन्तनस्य सीमा वर्तते। शास्त्रग्रन्थेषु ये विचाराः प्रोक्ताः, विशेषव्याकरणादिषु ये विचाराः प्रोक्ताः, तस्य व्याप्तिः अन्यास्वपि भाषासु भवेत्, आङ्ग्लादिषु भाषासु अपि भवति। वस्तुतः भाषा सामान्यं नाम भाषा नाम किं, तस्य किं स्वरूपं स्यात् इत्येव तत्र चर्चा कृता वर्तते। संस्कृतस्य इति विशेषेण केवलं सीमा नास्ति। अतः
एते अंशाः यत् अस्माभिः चिन्त्यन्ते ते अंशाः वस्तुतः सर्वास्वपि भाषासु विशिष्य भारतीयभाषासु उपयुक्तमेव भवति। यदा संस्कृतभाषा अस्माकं भाषा शुद्धा भवति, अस्माकं चिन्तनमपि शुद्धं भविष्यति, अस्माकं प्रवृत्तिरपि शुद्धा भविष्यति। अत एव अयम् अंशः अस्माभिः स्वीकृतः वर्तते। इदानीं वयं केचन अंशाः अत्र तैः प्रस्तुताः वर्तते, अतिरिक्तमपि किञ्चित् वयं चिन्तयामः। तत्र प्रथममस्ति द्वितीयाविभक्तेः विषयः। किं भवति? द्वितीयाविभक्तेः प्रयोगः कर्मबोधनार्थं कुर्मः। तत्र रूपं कीदृशं भवति इति विषये बहूनां संशयः भवति। राम अकारान्तादीनां रूपं जानन्ति, अकारान्तादीनां रूपं जानन्ति, अतः तत्र क्लेशः न भवति। किन्तु यदा विशिष्य स्त्रीलिङ्गादिषु आगच्छन्ति, इदानीम् अत्र प्रथममस्ति भक्तः योगीं नमति। वस्तुतः योगी शब्दः हरिशब्दवत् नास्ति। योगिन् इति नकारान्तः अस्ति इत्यतः तत्र योगिनः इत्येव तत्र वक्तव्यम्। बहुधा तत् जायते नकारान्तशब्देषु इयं भ्रान्तिः। यतः नकारान्तशब्दाः ये वर्तन्ते तेषां प्रथमारूपं तु आकारान्त वा इकारान्तादि वा दृश्यते, अनन्तरं दीर्घः भवति इत्यतः तद्भ्रान्त्या वयं किं कुर्मः? आकारान्तादिवत् अथवा इकारान्तादिवत् तस्य प्रयोगं कुर्मः। किन्तु तत्तु दोषाय भवति। सः नकारान्तरूपं तत्र वस्तुतः भवति। एवं भगिनी शब्दः इकारान्तः, स्त्रियाम् इकारान्तशब्दः अयं वर्तते, तदा तु भगिनी इत्येव तत्र भवति। नदी नदी नद्यः नदीः इत्येव द्वितीयान्तं रूपं तस्य भवति। एवं लेखन्य कथयामपि समानमेव अस्ति लेखन्यः इति। यद्यपि प्रथमा बहुवचनं भवति, किन्तु द्वितीया बहुवचने तु लेखन्य लेखनी इत्येव वक्तव्यम्। एवं चतुर् इति शब्दः अकारान्तवत् चत्वारः इति अस्ति इत्यतः कस्यापि अकारान्तवत् तस्य प्रयोगं कुर्मः। त्रिचतुरः इत्यादि तत्र वस्तुतः चतुरः इत्येव तत्र भवति। चतुर् इति देवशब्दः, अतः चतुरः इति भवति। एवं पितृशब्दः, तत्र पितृ इति ह्रस्वः बहुभिः क्रियते ऋकारान्तेषु। तत्र वस्तुतः ऋकारान्ते किं भवति? तस्य ऋकारस्य दीर्घः तत्र भवति। पितॄन् इति दीर्घऋकारान्तं रूपं प्रयोक्तव्यं भवति। एवं पिता, पिता इति शब्दः यः वर्तते तस्य द्वितीया एकवचने वस्तुतः पितरम् इत्येव तत्र दीर्घः न भवति। पितरं भ्रातरम् इत्येव तत् भवति, किन्तु धातारम् इति तु तत्र दीर्घः भवति। दीर्घस्य व्यवस्थायां तथा अस्ति, सर्वत्र दीर्घः न भवति। त्रित्रचन्दादिषु प्रत्ययेषु एव दीर्घः भवति। पितृशब्दः तत्र आगच्छति। अतः पितरं मातरम् इत्येव तत्र भवति। यदि मातारम् इत्युच्यते, मातरौ मातरः इति अम्बावाचकस्य भवति,
माता मातारो मातारः इत्यपि रूपं वर्तते, किन्तु तस्य अर्थः अन्यः भवति। इदमेव प्रथमं प्रयुक्तम् उक्तमासीत्। यदि शब्दः किञ्चित् अन्यः भवति, अर्थस्यैव महान् भेदः तत्र भविष्यति। तत्र मापनकर्ता इत्यर्थः भवति। यः मापनं करोति सः माता। यः मातारौ इति यदि वदति, मातारम् इति वदति चेत् अम्बा इत्यर्थः न वर्तते, अपार्थः तस्य भविष्यति इत्यतः अर्थान्तरमन्यत् भवति इति तद् द्रष्टव्यम्। एवं भवच्छब्दः प्रथमायां यद्यपि नकारान्तः तत्र नुमात्मना भवति, भवान् भवन्तौ भवन्तः, किन्तु यदा द्वितीया बहुवचनं भवन्तं भवन्तौ भवतः इत्येव तस्य रूपं भवति। प्रायः एतत् सर्वं तु यद्यपि भवन्तः जानन्ति, किन्तु किञ्चित् स्मारणीयं, यतः व्यवहारे एते अंशाः कदाचित् अस्माकमपि श्रद्धायां न भवति चरिति अन्यत् रूपं वयं कथयामः। इदानीम् अयमेकः प्रयोगः। बहुभ्यः वर्षेभ्यः अहं कार्यं करोमि इत्यादि सामान्यतया वयं वदामः। अत्र बहुभ्यः वर्षेभ्यः कार्यं करोति, बहुभ्यः वर्षेभ्यः न दृष्टवान्, बहुभ्यः मासेभ्यः भवान् गृहं नागतवान्। केवलं बहुशब्दप्रयोगेणैव, यतः अस्माकं प्रादेशिकभाषासु तथा प्रयोगः भवति। बहुत दिन से आपको देखा नहीं, तत्र तु केवलं बहुत दिन से इत्यनेनैव अर्थः सिद्धः भवति। मराठीभाषां न जानामि, यतः तादृशशब्दः प्रयोक्तुं न शक्यः। हिन्दीभाषायां तथा उच्यते, बहुत दिन से देखा नहीं, बहुत दिन से आया नहीं। तत्प्रभाववशात् बहुभ्यः इति केवलं बहुशब्दः प्रयुक्तः भवति, किन्तु तत्र अस्माकम् इष्टस्य अर्थस्य सिद्धिः यदि अपेक्षते तर्हि बहुभ्यः इत्येव प्रयोक्तव्यम्, आं प्रयोक्तव्यमस्ति। नाम मर्यादावचने तत्र आङ् प्रयोगः विहितः अस्ति, तदा एव सः अर्थः इष्टः अर्थः लभ्यते। एवं एतावान् कालः इति अस्माकमस्ति, कालसीमा काचित् वर्तते, तस्याः कालसीमायाः यदि निर्धारणं कर्तुम् इच्छति तत्र आङ् प्रयोगः कर्तव्यः। अतः तादृशेषु प्रयोगेषु सर्वदा एव इति उक्त्वा एव तत्र उक्तम्, बहुभ्यः वर्षेभ्यः, तत्र पञ्चमी एव तत् भविष्यति। मर्यादावचने तु पञ्चमी एव भवति। बहुभ्यः वर्षेभ्यः भवतः दर्शनं न जातं, बहुभ्यः वर्षेभ्यः अत्र कार्यं करोमि, बहुभ्यः कालात् एव प्रचलति इत्येवम् अस्माकं प्रयोगः यदा भवति इति उपसर्गपूर्वकतया प्रयोगः कर्तव्यः, तदा एव ईप्सितस्य अर्थस्य सिद्धिर्भवति। इदं तु प्रायः सर्वेषां सामान्यतया ज्ञानं स्यात् इति अहं चिन्तयामि। करोति इत्यस्य तत्र करोति कुर्वन्ति इति बहुवचनरूपमस्ति, यतः तत् सामान्यतया कुर्वन्ति अस्ति, यतः अन्यत्र धातुषु तथा दृष्टम् अस्ति इत्यतः तद् भ्रान्तिवशात् अत्रापि तथा करोति, किन्तु तत्र तु समागमः न भविष्यति। कुर्वन्ति अस्ति इति न भवति, कुर्वति इत्येव तत्।
लकारव्यवस्था वर्तते। तस्य लकारस्य केचन अर्थाः वर्तन्ते, किन्तु लकारे एव अपरः अपि अंशः वर्तते, केवलं कालस्य एव नास्ति। आङ्ग्लभाषायां वदामश्चेत् मूड्स् इत्युच्यते, टेन्स् एण्ड् मूड्स्। कालस्य विषये अपि भवति, एवं तदतिरिक्ततया केषाञ्चित् अंशानामपि लकारेण बोधः भवति। तत्र विशिष्य लोट् लकारः, लोट् लिङ् विधिलिङ्, आश्रयलिङ् विधिलिङ्, लिङ् लकारः लोट् लकारः, एतयोः कालविषयकबन्धः नास्ति। यस्मिन् कस्मिन्नपि काले भवन्तः प्रयोगं कुर्वन्तु, तेषां वस्तुतः कालेन सह सम्बन्धः नास्ति। कालेन सह सम्बन्धः लट् लिट् एतादृशानाम् एव भवति। लङ् एतेषामेव वस्तुतः कालेन सम्बन्धः भवति, नाम तादृशप्रयोगे कृते तस्मिन्नेव काले तत् सीमितं भवति। लोट् लिङ् एतयोः तथा नास्ति, तत्र विध्यादयः अर्थाः भवन्ति। अतः यदा भविष्यत्कालेपि श्वः भवान् इदम् आनयतु इत्येतावता एव कार्यं सिद्ध्यते। भवान् इदं ददाति इत्युच्यते चेदेव वस्तुतः श्वः अपि वा भवतु, ह्यः इति वा भवतु, कालविषयसीमा तत्र नास्ति। किन्तु अस्माकं तादृशं भ्रान्तिः भवति, कालविषयकं यदा भविष्यत्कालिकं वक्तव्यं तर्हि तदपि योजयित्वा ददातु इति वक्तव्ये दास्यतु, एवम् आगमिष्यतु, आगच्छतु इत्येव पर्याप्तमस्ति। यतः विधिः यदा भवति, विधेः अर्थः कालेन सीमितः नास्ति। भवान् श्वः आगच्छतु इति श्वः इत्यनेनैव शब्देन कालः निर्धारितः, तर्हि पुनः तत्र कालस्य निर्धारणं विशेषेण कर्तव्यं नास्ति। अतः विधिं प्रयोगे यदा विधिः नाम लोट्लकारो वा भवतु लिङ्लकारो वा भवतु, तत्र स्य इत्यादि प्रत्ययानां योजनं न कर्तव्यम्। तत्र केवलं लोट्लकारस्यैव प्रयोगः कर्तव्यः। आगच्छतु, ददातु, पश्यतु, श्वः पश्यतु, तद् वक्तुं शक्यते। अतः तत्र अस्माभिः एतादृशांशः न कर्तव्यः। अपरः विषयः अस्ति संख्यायाः यदा निर्धारणं भवति। संख्यानिर्धारणं यदा अस्माभिः करणीयं भवति, तत्र यदा प्रथमः, द्वितीयः, तृतीयः, चतुर्थः, पञ्चमः, सप्तमः, अष्टमः इत्यादि सर्वत्रापि मा इति श्रूयते इति कृत्वा षड् इत्यत्रापि बहुभिः प्रयोगं करोति। षष्ठमः तत्र षष्ठः इत्यनेनैव कार्यं सिद्ध्यति। तत्र लोपः तस्य विहितः अस्ति, तथा षष्ठः अध्यायः, षष्ठः पुरुषः, षष्ठः बालकः इति सर्वत्रापि षष्ठः इत्यनेनैव तत् सिद्ध्यति। किञ्चित् मध्ये योजनीयम् इति नास्ति, यद् योजयति चेदेव भवति इति नास्ति, प्रत्ययं विनापि तत्र बोधः भवति। एवं पञ्चदशतमः अध्यायः इति तमप्रत्यययोगः क्रियते। तत्र वस्तुतः कमठयोगस्य अपेक्षा नास्ति। दश इति यदा भवति, दशमः इति जातं, तदनन्तरम् एकादशः, द्वादशः इति संज्ञापूर्वे तस्य लोपः विहितः अस्ति। यथा एकादशः, द्वादशः, त्रयोदशः एवं रूपेण प्रयोगेणैव तत् सिद्ध्यति। अतः तत्र
पञ्च षट् तदा संख्यां योजयित्वा त्रिचतुरः पञ्चषट् तत्र पञ्चशानि पञ्चशः इत्येव तत्र शब्दः भविष्यति पञ्चषट् इति तस्य तद्योगरूपेणैव शब्दः वक्तव्यः इति नास्ति पञ्चशः इत्येव पर्याप्तमस्ति षड् इत्यस्य तत्र शः इत्यनेनैव ग्रहणं सम्भवति तदा पञ्चशानि एवं पञ्चशाः इति तद्वद्रूपाणि गच्छन्ति षट् इति पृथक् तत्र उल्लेखः कर्तव्यः नास्ति यदि क्रियते सः दोषः इति नास्ति यदि कर्तव्यं तर्हि पञ्च षट् कैकं दत्वा तत्र पृथक् पृथगेव तद्लेखनं पञ्च वा षड् वा इत्यर्थे एकशब्दः न भविष्यति पञ्च षट् यानानि वर्तन्ते इति पृथगेव पञ्च षट् इति पृथगेव वदति तदा युगपत् क्रियते समासे क्रियमाणे पञ्चशानि इति रूपं भविष्यति एवं विंशतिः तत्र विंशतिः इति तु संख्या अस्ति किन्तु यदा निर्धारणं भवति इत्यस्य लोपः तत्र भवति उपविंशः विंशः इत्येव तत्र रूपं भवति विंशः अध्यायः उपविंशः जनाः इति तस्य केवलं विंशः इत्येव रूपं तत् भवति इति न योजनीयं तत्र अपरमेकमस्ति सामान्यतया इदं तु सर्वैः क्रियमाणदोषः वस्तुतः अभिज्ञाः अपि एतत् कुर्वन्ति वयमपि कुर्मः कदाचित् क्रान्तिवशात् समयस्य प्रश्नः यदा क्रियते कार्यक्रमः कति वादने भवान् कति वादने आगच्छति तथा कति शब्दः संख्यानिर्धारणविषये अस्ति कति रूप्यकाणि सन्ति कति बालकाः सन्ति सर्वत्रैव संख्यानिर्देशः अस्ति यतः तत्र कति इति शब्दस्य प्रयोगः अस्ति अत्रापि समयस्य संख्यानिर्देशः अस्ति खलु त्रिवादने चतुर्वादने अतः संख्यायाः तत्र निर्धारः अस्ति इति कृत्वा तद्भ्रान्त्या बहवः प्रायः बहवः इति न प्रायः सर्वेपि कति वादने गच्छामः इदानीम् एवमपि भवति यदि अस्माकं राजनैतिकदृष्ट्या पश्यामश्चेत् एतस्य बहुमतमस्ति इत्यतः वस्तुतः अयं प्रयोगः साधु इति मन्तव्यः अस्ति बहुमतदृष्ट्या यदि प्रयोगं पश्यामः तर्हि अवश्यं प्रतिवादने इति प्रयोगः वस्तुतः साधु इति मन्तव्यः अस्ति विद्वांसः अपि तथा प्रयोगं कुर्वन्ति किन्तु शास्त्रे तु तथा नास्ति तथा कति इति केवलं यत्र संख्यामात्रस्य निर्धारणं भवति तत्रैव प्रयोगः कर्तव्यः संख्या एव यदा उत्तरं भवति तत्र तु वादनमिति समयः अस्ति प्रश्ने क्रियमाणे किं भवति प्रतिवादने दशवादने अतः समयविषये कदापि प्रतिशब्दस्य प्रयोगो न कर्तव्यः कस्मिन् समये अथवा कदा इति प्रयोगः तत्र धाप्रत्ययः किं शब्दस्य भवति कदा कति इति वदति एकशब्दः प्रयोक्तव्यः कदा भवान् कदा आगच्छति कार्यक्रमः कदा आरभ्यते तस्य कदा इत्यस्य उत्तरं समयः एव दशवादने आरभ्यते मध्याह्ने आगच्छामि प्रातःकाले आगच्छामि प्रातःकाले आरभ्यते इति तत्र तु सर्वदा समयः एव तस्य उत्तरत्वेन आयाति अतः तद्विषये अवश्यं सर्वैः जागरूकैः भवितव्यं कति वादने इति न कदा अथवा कस्मिन् समये समयः स्पष्टतया कस्मिन् समये दोषः नास्ति इदमेकम् आरभ्यते आरभते एतेषां विषये संशयः बहूनां भवति
आरभ्यते तत्र आरभ्यते इति कर्मणि प्रयोगे वर्तते आरभते इति तु कर्तरि प्रयोगे वर्तते वयं सर्वत्रैव इदानीम् आरभ्यते इति प्रयोगं कुर्मः यतः दिवादिगणित्वं मत्वा दिवादिगणधातवः भवन्ति तेषां प्रयोगे तु यत् प्रत्ययः तत्र भवति अतः तथा भ्रान्तिः अस्माकं भविष्यति किन्तु तथा नास्ति तत्तु आरभते इति कर्तरि प्रयोगः आरभ्यते इति तु कर्मणि प्रयोगः भवति अतः यदा कार्यक्रमः आरभ्यते कार्यक्रमम् आरभते इति उभयसाधकस्य प्रयोगः भवति अनयोः व्यामिश्रणं बहुत्र दृश्यते निष्ठाप्रत्ययः सर्वे जानन्ति निष्ठाप्रत्यये सामान्यतया ता तवतु इत्यस्ति यथा ता तवान् इति योजनेन अस्माकं सिद्ध्यति इति सामान्यक्रमः अस्ति गम धातुः अस्ति गतः गतवान् सुख धातुः अस्ति सुप्तः सुप्तवान् विष धातुः अस्ति उपविष्टः उपविष्टवान् ये सर्वत्रैव त तवतु इति योगेन निष्ठाप्रत्ययरूपाणि सिद्ध्यन्ति इत्यतः तद्दृष्ट्या पच धातोः अपि तथा प्रयोगं कुर्मः पक्वः पक्तवान् पक्तं पक्तः किन्तु तथा नास्ति केचन धातवः केवलं पच धातुः एव नास्ति एवम् अस्माकं निद्रा शब्दः प्रयोगः निद्रा इति निद्रितवान् खलु सः निद्रितवान् अस्ति इति निद्राशब्दस्यापि तवतु प्रयोगं कुर्मः किन्तु सोऽपि दुष्टः एव तथा पचधातोः किं भवति पक्ववान् इत्येव रूपं तत्र काचित् कथापि वर्तते महाभाष्यविषये एवम् उच्यते महाभाष्यं कदाचित् लुप्तमासीत् कथमिति चेत् पाठ्यन्तः पतञ्जलिमहर्षिः स तु शेषावतारः इत्युच्यते अतः सहस्रगुणः सः भवति अत्यन्तं भीकरं स्वरूपं तस्य भवति अतः सः किं करोति यवनिकां संस्थाप्य यवनिकायाः पृष्ठतः उपविशति छात्राः शिष्याः पुरतः उपविशन्ति तत्र पाठनं भवति कदाचित् किं जातं कोपवशात् नाम किमपि पृष्टं सम्यक् उत्तरं न दत्तं तस्मात् कोपवशात् महर्षिणा शापः दत्तः सर्वेपि शिष्याः भस्मीभूताः किन्तु एकः शिष्यः सः किं कृतवान् आसीत् मध्ये वर्गस्य मध्ये एव अनुक्त्वा गतवान् एवमेव सः पृष्ठतः उपविष्टः ततः उत्थाय गतवान् यतः यवनिका अस्ति अतः द्रष्टुं न शक्यते एवं गत्वा यदा सः पुनरागतवान् सर्वेपि मृताः दृश्यन्ते मुनिः दुःखितः अस्ति इदानीं मम विद्या कथं एतावता प्रयासेन मया कृतः सर्वोऽपि प्रयासः कृतः जातः इति दुःखितः अस्ति एषः उक्तवान् चिन्ता मास्तु अहमस्मि तदा पृष्टवान् कथं भवान् प्रेक्षितः सर्वेपि भस्मीभूताः खलु मम दर्शनेनैव सर्वे भस्मीभूताः सन्ति भवान् कथं प्रेक्षितः अहमेव मध्ये गतवान् आसम् इदानीम् आगच्छामि तर्हि अनुक्त्वा गतवान् वर्गकाले उपविष्टः अस्ति कश्चित् छात्रः अस्माकं कृते तु सः अनुभवः सामान्यः अस्ति वयं विश्वविद्यालये महाविद्यालये पाठयामः तर्हि तत्सर्वं द्रष्टुम् अस्माकं
पश्यामश्चेदेव अस्माकं क्लेशः भवति। छात्राः स्वेच्छाचारिणः तत्र भवन्ति। भवतां तु दुर्धानुभवः न भवति। शालासु न्यूनातिन्यूनं वचनं पालयित्वा गन्तव्यं चेत् पृष्ट्वा एव गच्छन्ति। तर्हि एवम् अपृष्ट्वा कथं गतवान्, अतः त्वं ब्रह्मराक्षसो भव इति शापं दत्तवान्। सः ब्रह्मराक्षसः जातः। तर्हि इदानीं विद्या अस्ति, विद्यायाः कथं प्रचारः भवति? तदा महर्षिणा उक्तं, यं कञ्चित् सम्यक् तादृशं जनं भवतः समीपं यदा आगच्छन्ति तत्र वृक्षे वसति, तत्र यदा अधः आगच्छति भवान् इदं पृच्छतु, पचेर्निष्ठायां किं रूपम्? यः सम्यक् उत्तरं ददाति तस्य कृते शिक्षणं ददाति, तस्य कृते अयं ग्रन्थः पाठनीयः, तदा तव मोक्षो भविष्यति। इदानीं सः ब्रह्मराक्षसो भूत्वा तत्र वृक्षे वसति। तत्र ये आगच्छन्ति तान् सर्वान् पृच्छति, पचेर्निष्ठायां किं रूपम्? सर्वेपि पक्तं पक्तं पक्तम् इति वदन्ति, सर्वेपि भक्ताः भविष्यन्ति, ब्रह्मराक्षसेन भक्ताः भविष्यन्ति। तदानीम् एककालं कश्चित् आगतवान्, सः उक्तवान्, पचेर्निष्ठायां किं रूपं पक्वम्? तर्हि तं पाठितवान्। वटवृक्षः अस्ति, यतः वटपत्रे उपरि उपविश्य ब्रह्मराक्षसः लिखित्वा क्षिपति, एषः पठति इति एवं रूपेण सः ग्रन्थः सर्वोऽपि तस्मै पाठयित्वा तत्र मोक्षं प्राप्तवान् इति कथा अस्ति। तत्र अयमेव प्रश्नः कृतः, वैयाकरणः सः योग्यो वा न वा इति ज्ञातुम् अयमेव प्रश्नः कृतः, पचेर्निष्ठायां किं रूपम्? अतः सर्वेषां भ्रान्तिः आवहो कालात् इदमस्ति, इदमिदानीम् आरब्धम् इत्यपि नास्ति। अतः अत्र पक्वः इति भवति। एवं निद्रा इत्यत्रापि वस्तुतः निद्रा इति किं भवति? द्राधातोः रूपम्। द्राधातोः रूपं भवति इत्यतः तत्र नकारः भवति, नकारस्य नत्वं भवति। निद्राणवान् इत्येव भवति। निद्रितवान् इति न, निद्राणवान् इत्येव प्रयोगः कर्तव्यः। अतः अयमेकः अंशः वर्तते। आनुषङ्गिकतया एकं स्मृतं, यतः टप्रत्ययः अस्ति, अतः आनुषङ्गिकतया स्मृतः एकः अंशः अस्ति, तदपि अहं सूचयामि। किमस्ति? तुमुन् प्रत्ययविषये तत्रापि बहूनां भ्रान्तिः भवति। वयं तुमुनः प्रयोगं कुर्मः। तुमुन् प्रत्ययः, तुमुन् प्रत्ययस्य प्रयोगः भवति यदा क्रियार्थक्रिया भवति। इदानीं भोक्तुं गच्छामि, पठितुम् आगच्छामि इति क्रियार्थक्रिया भवति चेत् तत्र तुमुनः प्रयोगः भवति इति सर्वे जानन्ति। इदानीम् अत्र प्रश्नः भवति, यासापि क्रियार्थक्रिया भवति चेत्, क्रियार्थक्रिया अस्ति चेत् तुमुन् भवति इत्युक्तं, तर्हि तुमुन्नरो क्रियायाः क्रियार्थायाः सूत्रे तदेव अस्ति। तर्हि अन्यस्य विषये यदा वदामि, इदानीं भवतः कृते वदति, भवान् श्वः आगच्छतु इति सः महोदयः सूचितवान् अस्ति। कश्चित् वदति, एनं सूचयतु, सः श्वः आगच्छेत्। तर्हि तद् वयं कथं वदामः? श्वः आगच्छतु इति एकः सूचितवान्। इदानीम् अध्यापकः प्राध्यापकः कस्यचित् छात्रस्य कृते उक्तवान्, भवान् श्वः आगच्छतु। भवन्तः तत् सूचयतु, भोः तत्र गत्वा तत् वक्तव्यमस्ति। तदा सामान्यतया वयं कथं वदामः? भवन्तम् आगन्तुम् अध्यापकः
इति सामान्यतया वयं तथा कुर्मः, बहवः तथा कुर्वन्ति। भवन्तम् आगन्तुम् उक्तवान् अस्ति, किन्तु अयं प्रयोगः वस्तुतः अयुक्तः प्रयोगः अस्ति। कुतः? तुमुनः प्रयोगे यद्यपि क्रियार्थक्रिया अस्ति तर्हि तुमुन् भवति इति उच्यते, तत्रापि इदं द्रष्टव्यं समानकर्तृकत्वम् अस्ति वा न वा। द्वयोः क्रिययोः कर्ता एकः एव भवति चेत् तत्रैव तुमुन् प्रयोक्तव्यः। यथा क्वाप्रत्ययः, क्वाप्रत्ययस्य विषये यथा उच्यते तत्र तु सूत्रे एव साक्षात् उक्तमस्ति समानकर्तृकयोः पूर्वकाले भूत्वा गच्छति, पठित्वा आगच्छति। किन्तु तुमुनः विषये यद्यपि सूत्रे साक्षात् तथा उल्लेखः नास्ति, तथापि समानकर्तृकत्वम् अस्ति इति स्वीकृतमस्ति। तथा एव शिष्टानां प्रयोगाः दृश्यन्ते, व्याख्यास्वपि तथैव व्याख्यातमस्ति। दीक्षितान्यः सर्वेपि, दीक्षितनागेशान्यः सर्वेपि तत्र समानकर्तृकत्वम् इत्युपाधिः वर्तते। अतः एवं वयं वक्तुं न शक्नुमः यत् भवन्तम् आगन्तुम् अध्यापकः उक्तवान् इति वक्तुं न शक्नुमः, यतः आगमनक्रियायाः कर्ता अस्ति भवान्, वदनक्रियायाः कर्ता अस्ति अध्यापकः। तर्हि कर्तृभेदः अस्ति इत्यतः तादृशेषु प्रयोगेषु पुनः प्रयोगे तथा कर्तुं न शक्नुमः। अतः अस्माभिः तत्र जागरूकैः भवनं, तत्र सर्वदा एव एवमेव प्रयोगः, भवान् आगच्छतु इति अध्यापकः उक्तवान्, भवान् लिखतु इति सः सूचितवान् इत्येव तत्र प्रयोगः कर्तव्यः, तत्र पुनः प्रयोगः कर्तव्यः। यत्र समानकर्तृकत्वमस्ति तत्रैव पुनः प्रयोगः कर्तव्यः इति अयमंशः अपि ज्ञातव्यः अस्ति। पुनः समासान्तप्रत्ययः, समासान्तः कश्चन प्रत्ययः, केचन प्रत्ययाः वर्तन्ते। तत्र मुख्यः अस्ति टच् इति प्रत्ययः। राजाः सर्वेभ्यः टच् इति सूत्रेण तद् विधीयते। सामान्यतया भवन्तः जानन्ति राजन् शब्दः नकारान्तः अस्ति। राजा, राजानौ, राजानः, अतः तस्य षष्ठी राज्ञः इति भवति, राज्ञी, राजनी इत्येव तत् भविष्यति। किन्तु यदा समासः भवति, यत्र अनेन शब्देन सह युज्यते महाराज, अकारान्तो भविष्यति। राजन् इति शब्दः समासे तु अकारान्तवत् एव भवति, अकारान्तः भवति, अकारान्तवदेव तस्याः प्रक्रिया चलिष्यति। अतः यत्र कुत्रचित् समस्तं रूपमस्ति चेत् तत्र सर्वदा अकारान्तरूपस्य प्रयोगः कर्तव्यः। यथा शिवाजी राजा इति अस्ति, तर्हि शिवाजीराजस्य, महाराजः, महाराजस्य, महाराजः इत्येव वक्तव्यं, महाराजा इत्यपि न, अकारान्तवत् न, नकारान्तवत् नास्ति इत्यतः महाराजः, शिवाजीराजः, राजस्य इत्येव तत्र प्रयोगः भवति। व्यस्ते तु तथा नास्ति। व्यस्तप्रयोगः यदा क्रियते तत्र तथा न प्रयोगः कर्तव्यः। एवं पतिशब्दविषये अपि अस्ति। पतिशब्दः यदा समासे प्रयोगः क्रियते तत् टच् प्रत्ययः नास्ति। पतिशब्दस्य समासे एव पतये, हरये इतिवत् रूपाणि भवन्ति। समासः नास्ति चेत् केवलपतिशब्दश्चेत् पत्ये इत्येव प्रयोगः। सीतापतिः, सीतापतये, गणपतिः, गणपतये इत्येव तत्र भवति। केवलः पतिशब्दः चेत् पत्ये इत्येव भवति। पत्ये इत्येव तत्र प्रयोगः कर्तव्यः, तत्र पतये इति नास्ति। तर्हि शङ्का स्यात्, सीतायाः पतये नमः
तद् आर्षप्रयोगः आर्षत्वात् साधु इति वयं वदामः आर्षप्रयोगः यः वर्तते तत्तु यथा प्रयुक्तं तथैव तत् साधु अस्ति तस्य अनुकरणं वयं कर्तुं न शक्नुमः आर्षप्रयोगविषये इदमस्ति तत् तैः यथा प्रयुक्तं ऋषिणा प्रयुक्तं यत् तत् तन्मात्रं साधु तस्य अनुकरणं कृत्वा अहमपि तथा पुनः करोमि इति चेत् तत् दोषाय भवतः कृते इदं नास्ति तत् तेषामेव अस्ति एवं सत्यमेव जयते इत्यादिषु अतः आर्षप्रयोगः वर्तते चेत् आर्षप्रयोगे अस्माभिः सर्वदा इदं ज्ञातव्यं सः प्रयोगः यत्तु प्रयुक्तः ऋषिभिः तत् तथैव साधु इत्येव अर्थः तस्य अनुकरणं कुर्वन् अस्माभिः अन्यत् किञ्चित् प्रयोक्तव्यम् इत्यस्ति चेत् तत् अयुक्तं भवति तत् दोषाय भवति इति अस्ति यदि तर्हि प्रयोगविषये अस्ति विशेष्य इदन्तु हिन्दीभाषायां बहुधा इयं समस्या हिन्दीभाषिणः ये वर्तन्ते तेषां कृते इयं समस्या अधिकतया वर्तन्ते अन्यत्र अहं जानामि तत्र चेत् इति शब्दः एकः वर्तते यदि यदि तर्हि वर्तते उभयोः वस्तुतः समान एव यदि तर्हि इति शब्दाभ्यां यो अर्थः प्रोक्तः वर्तते कार्यकारणभावसम्बन्धः यः कल्पितः वर्तते स एव चेत् इत्येकेनैव शब्देन उक्तः अतः यदा चेत् शब्दप्रयोगः क्रियते तदा यदि इति शब्दस्य प्रयोगो न कर्तव्यः यदा यदि इति प्रयोगः अस्ति तर्हि इत्येव तत्र भवति कार्यकारणभावसम्बन्धः चेत् इति स्वतन्त्रतया तद् भवति इदानीं प्रथमे वाक्ये तत् अस्ति यदि जनाः श्रद्धया कार्यं कुर्वन्ति चेत् देशस्य प्रगतिः सिद्ध्यति तत्र यदि शब्दः त्यक्त्वा भवन्तः पठन्तु साधु एव अस्ति जनाः श्रद्धया कार्यं कुर्वन्ति चेत् देशस्य प्रगतिः सिद्ध्यति एतावता एव अर्थः अभिहितः भवति अतः विशेषेण तत्र पुनः यदि शब्दस्य प्रयोगः कर्तव्यः इति नास्ति यदि शब्दप्रयोगः तर्हि इत्येव प्रयोगः अतः इतोपि वस्तुतः विषयाः सन्ति किन्तु अयं विषयः अत्यन्तं विस्तृतः अस्ति अपेक्षते चेत् दशदिनान्यपि वयं चर्चयितुं शक्नुमः नो चेत् दशसु निमेषेषु अपि समापयितुं शक्नुमः इति अतः अतः कार्यफलाकन्यायेन अंशतः किञ्चित् सङ्गृहीतं तस्यैव अत्र प्रस्तुतिः अस्माभिः कृता वर्तते इदं केवलं दिङ्मात्रमेव दर्शितः इतोपि तादृशप्रयोगाः वर्तन्ते तादृशांशाः तत्तु अस्माभिः स्वयमेव तत् संशोधने स्वयमेव किञ्चित् द्रष्टव्यमस्ति यत् अयं प्रयोगः कथं किं तस्य कीदृशस्वरूपम् अस्माकं वर्तते तस्य इत्यादि अस्माभिः तत् चिन्तनीयं भवति अतः साधु शब्दानां भाषायाः प्रयोगायाः